मम प्रियाः देशवासिनः नमस्कारः। सामान्यतया कालोऽयम् उत्सवस्य भवति। नैकत्र मेलकानि आयोज्यन्ते, धार्मिक पूजापाठाः विधीयन्ते। कोरोना संकटकाले अस्मिन् जनेषु उल्लासस्तु अस्ति, उत्साहः अपि वर्तते। किञ्च अस्माकं मनांसि संस्पृशेत् तादृशम् अनुशासनम् अप्यस्ति। सुबहु एकरूपेण पश्यामः चेत् नागरिकेषु दायित्वस्य अनुभूतिः अपि अस्ति। जनाः स्वीयावधानं सन्धारयन्तः, अपरेषाम् अवधानं धारयन्तः नैजानि दैनन्दिनी कार्याणि अपि आचरन्ति। देशे सम्पद्यमाने प्रत्येकमपि आयोजने येन प्रकारेण संयमः कृच्छ्रत्वं च क्रमेऽस्मिन् अनुपाल्यते तद्धि अभूतपूर्वम्। गणेशोत्सवः अपि कुत्रचित् ऑनलाइन सद्यस्कः आमान्यते, तर्हि अधिकतरेषु स्थानेषु क्रमेऽस्मिन् पर्यावरणानुकूलाः श्रीगणेश प्रतिमाः स्थापिताः। सखायः, वयं वृत्तमेकं यदि सूक्ष्मेक्षिकया विचारयिष्यामः तर्हि तथ्यमेकं नूनम् अस्मदीयायाम् अवधानसरण्याम् आगमिष्यति। अस्मदीयानि पर्वाणि पर्यावरणं च, अनयोः मध्ये अतितरां गहनः सम्बन्धः। यत्र एकतः अस्माकं पर्वसु प्रकृति पर्यावरणाभ्यां साकं सहजीवनस्य सन्देशः अन्तर्निहितः अस्ति, तत्र अपरतः कानिचित् पर्वाणि तु प्रकृतेः रक्षार्थमेव आमान्यन्ते। यथा बिहारस्य पश्चिमीये चम्पारणे थारू आदिवासी समाजस्य जनाः शताब्देभ्यः षष्टिहोरापर्यन्तं लॉकडाउन इति आहुस्वित् तेषामेव शब्देषु कथ्यते चेत् षष्टिहोराणां बर्नापालनं कुर्वन्ति। प्रकृतेः रक्षार्थं बर्ना इत्येतत् थारू समाजेन स्वीय परम्पराणाम् अंगं विहितं, शताब्देभ्यः विहितम्। अस्मिन् अवधौ न कश्चन ग्रामम् आगच्छति, न वा कश्चन स्वीय गृहेभ्यः बहिः गच्छति। तथा च जनाः आमनन्ति यत् ते यदि बहिः गच्छेयुः, आहुस्वित् कश्चन बहिस्तः आगच्छेत्, तदा तेषां गमनागमनैः जनानां दैनन्दिनैः कार्यैः नूतनाः पादपाः, वृक्षाः च क्षताः भवितुं शक्नुवन्ति। बर्ना इत्यस्य आरम्भे अस्मदीयाः आदिवासिनः भगिनी भ्रातरः भव्यरीत्या पूजापाठम् आचरन्ति, तथा च तस्य समाप्तौ आदिवासी परम्पराणां गीतानां, संगीतस्य, नृत्यस्य च कार्यक्रमान् अपि सानन्दं सोत्साहं चायोजयन्ति। सखायः, एतेषु दिनेषु ओणं पर्व अपि सोत्साहं सभाज्यते। पर्वेदं चिङ्गं मासे भवति। अस्मिन् अवधौ जनाः किञ्चित् नूतनं क्रीणन्ति, निजगृहाणि सुसज्जीकुर्वन्ति, पुक्कलं निर्मान्ति, ओणं सादिया इत्यस्य आनन्दम् अनुभवन्ति। विविधाः क्रीडाः, स्पर्धा चापि भवन्ति। ओणं पर्वणः उल्लासस्तु सम्प्रति दूरं सुदूरं विदेशेषु प्रापितः। अमेरिका भवतु, यूरोपः वा स्यात्, आहुस्वित् खातीया देशाः भवेयुः, ओणं पर्वणः उल्लासं भवन्तः सर्वत्र प्राप्तुम् अर्हन्ति। ओणम् अन्ताराष्ट्रियोत्सवत्वेन विवर्धते। सखायः, ओणम् अस्माकं कृषिकर्मणा संयुक्तं पर्व अस्ति। अयं हि अस्माकं ग्रामीण अर्थव्यवस्थायै अपि नूतनारम्भस्य कालो भवति। कृषकाणां शक्त्या एव अस्मदीयं जीवनम्, अस्माकं समाजः च प्रचलतः। अस्माकं पर्वाणि कृषकाणां परिश्रमेण एव मनोरमाणि, रञ्जितानि च भवन्ति। अस्माकं अन्नदातारः कृषकाणां च जीवनदायिनी शक्तिः तु वेदेषु अपि सुबहु गौरवेण प्रणताः सन्ति। ऋग्वेदे मन्त्रोऽस्ति, अन्नानां पतये नमः, क्षेत्राणां पतये नमः। अर्थात् अन्नदात्रे नमस्कारः, कृषकाय नमस्कारः। अस्माकं कृषकाः कोरोना कालस्य कठिनासु परिस्थितिषु अपि स्वीयं सामर्थ्यं प्रमाणितवन्तः। अस्माकं देशे क्रमेऽस्मिन् आषाढीयस्य शस्यस्य वपनं विगतवर्षापेक्षया प्रतिशतं 7 अधिकतरं जातम्। धान्यानां वपनं प्रायेण प्रतिशतं 10, द्विदलानां प्रायेण प्रतिशतं 5, स्थूलान्नानां प्रायेण प्रतिशतं 3, तैलबीजानां प्रायेण प्रतिशतं 13, कार्पासस्य प्रायेण प्रतिशतं 3 च अधिकं वपनं जातम्। अहम् एतदर्थं देशस्य कृषकान् वर्धापयामि, तेषां परिश्रमं प्रणमामि। मम प्रियाः देशवासिनः, कोरोना कालखण्डेऽस्मिन् देशः
अनेकेषु व्यूहेषु युगपद एव युध्यति। किंच सहैव अनेकवारं मनसि प्रश्नः अयं समुद्भूतः यद् एतावत् दीर्घकालपर्यन्तं गृहेषु संरोधकारणात् मदीयानां लघुलघूनां बालमित्राणां कालः केन प्रकारेण याप्यते। तथा च अस्मादेव कारणात् गान्धीनगरस्य चिल्ड्रन् यूनिवर्सिटी बालविश्वविद्यालयः यो हि जगते स्वप्रकारकस्य पृथगेव प्रयोगः वर्तते, भारत सर्वकारस्य महिला बाल विकास मंत्रालयः, शिक्षा मंत्रालयः, सूक्ष्म लघु मध्यम उद्योग मंत्रालयः चैतैः सर्वैः सम्भूय वयं बालानां कृते किं कर्तुं शक्नुमः इति विषये मन्थनं कृतवन्तः, चिन्तनं चानुष्ठितवन्तः। मम कृते तु इदं सुतरां सुखदम् आसीत्, लाभकरी च अवर्तत, यतो हि अन्यतर प्रकारेण मत्कृते अपि किञ्चित् नूतनम् अवगन्तुं नवीनं च शिक्षितुम् अवसरो लब्धः। सखायः अस्माकं चिन्तनस्य विषयः आसीत् क्रीडनकानि, अपि च भारतीयानि क्रीडनकानि। वयं वृत्तमिदम् अचिन्तयाम यद् भारतीयाः बालाः नवनवीनानि क्रीडनकानि केन प्रकारेण अवाप्नुयुः। भारतं टॉय प्रोडक्शन इति क्रीडनकोत्पादने बृहत्तमं केन्द्रं केन प्रकारेण स्यात्। मनोगतं प्रसारणस्य श्रोतॄणां बालानां पितरौ क्षमां याचे, यतो हि सम्भवेत् यत् ते इतः परं मनोगतं प्रसारणस्य श्रवणानन्तरं क्रीडनकानां नवनवीनानाम् अभियाचनानां श्रवणस्य कदाचित् अभिनवमेकं कार्यं सम्मुखीकरिष्यन्ति। वयस्याः क्रीडनकानि एकतः क्रियाविवर्धकानि भवन्ति, अपरतश्च क्रीडनकानि अस्माकम् आकांक्षाः अपि उड्डापयन्ति। क्रीडनकानि केवलं मनांसि एव नैव रञ्जयन्ति, एतानि मनसः निर्माणमपि कुर्वन्ति, लक्ष्याणि चापि विरचयन्ति। मया कुत्रचित् पठितं यत् क्रीडनकानां विषये गुरुदेवः रवीन्द्रनाथ ठाकुरः कथितवान् यत् उत्कृष्टं क्रीडनकं तद् भवति यत् अपूर्णं भवेत्। एतादृशं क्रीडनकं यत् अपूर्णं भवेत्, अपि च बालाः मिलित्वा क्रीडन्तः एव तत्पूर्णं कुर्युः। गुरुदेवः ठाकुरः अकथयत् यत् सः यदा कनिष्ठः आसीत् तदा स्वीयकल्पना द्वारा गृहे प्राप्यैः वस्तुभिः एव निजमित्रैः सार्धं स्वीयानि क्रीडनकानि क्रीडाः च विदधाति स्म। परं च एकदा शैशवस्य तेषु आनन्दोल्लासमयेषु क्षणेषु ज्येष्ठानां हस्तक्षेपः अभवत्। एवं जातं यत् तेषाम् अन्यतमः सखा एकं बृहत् सुन्दरं च वैदेशिकं क्रीडनकम् आदाय सगर्वम् आगतः। साम्प्रतं सर्वेषां सखीनां ध्यानं क्रीडापेक्षया क्रीडनके स्थिरीभूतम्। प्रत्येकमपि बालस्य आकर्षणकेन्द्रं साम्प्रतं क्रीडा नैवासीत्, क्रीडनकं संवृत्तम्। यः बालः अधुना पर्यन्तं सर्वैः सार्धं क्रीडति स्म, सर्वैः साकं वसति स्म, सर्वैः सह आत्मानं संयोजयति स्म, क्रीडायां सुतरां निमज्जति स्म, सः इतः परं दूरे स्थातुम् आरभत। अन्यतम प्रकारेण शेषबालैः साकं भेदभावः तस्य मनसि रूढः जातः। महार्घेषु क्रीडनकेषु रचनात्मक कार्यार्थम् अपि किञ्चित् नासीत्, शिक्षणार्थमपि किञ्चित् नासीत्। अस्यायम् अर्थः यत् एकेन आकर्षकेण क्रीडनकेन एकः उत्कृष्टः बालः कुत्रचित् दमितः, विलोपितः, म्लानीकृतः च। अपरैः शब्दैः एवं वक्तुं शक्यते यत् अमुना क्रीडनकेन धनस्य, ज्येष्ठत्वस्य च प्रदर्शनं कृतं, परं च तस्य बालस्य रचनात्मक भावः संवर्धनात् विकसनाच्च अवरोधितः। क्रीडनकं तु आगतं, परं च क्रीडा समाप्ता, बालस्य विकसनं चापि प्रणष्टम्। अतः गुरुदेवः कथयति स्म यत् क्रीडनकानि तादृशी स्युः यानि बालस्य बाल्यं बहिः निष्कासयेत्, तस्य रचनात्मिकां क्रियां समक्षम् आनयेत्। बालानां जीवनस्य पृथक् पृथक् पक्षोपरि क्रीडनकानां यः प्रभावोऽस्ति तमाधृत्य राष्ट्रिय शिक्षा नीतौ अपि समधिकम् अवधानं प्रदत्तम्। क्रीडावसरे शिक्षणं, क्रीडनकानां संरचना शिक्षणं, क्रीडनकानि यत्र निर्मीयन्ते तत्रत्यः प्रवासः, एतत् समग्रमपि पाठ्यक्रमस्य अङ्गत्वेन विहितम्। वयस्याः अस्माकं देशे स्थानीयानां क्रीडनकानाम् अति समृद्धा परंपरा प्रावर्तत।
अनेके प्रतिभाशालिनः कुशलाः च शिल्पिनः सन्ति ये हि समुचितानां क्रीडनकानां निर्माणे दाक्षं निर्वहन्ति। भारतस्य कानिचन क्षेत्राणि टॉय क्लस्टर्स अर्थात क्रीडनकानां केन्द्ररूपेण विकसन्ति। यथा कर्णाटके रामनगरम इत्यत्र चन्नापटना, आन्ध्रप्रदेशस्य कृष्णा जनपदे कोण्डापल्ली, तमिलनाडु राज्ये तंजौरः, असम राज्ये धुबरी, उत्तर प्रदेशे वाराणसी चेत्यादीनि अनेकानि स्थानानि सन्ति। नैकनामानि गणयितुं शक्यते। भवन्तः एतत् ज्ञात्वा आश्चर्यम् अनुभविष्यन्ति यत् ग्लोबल टॉय इंडस्ट्री इति वैश्विक क्रीडनकोद्योगः 7 लाख कोटि रूप्यकेभ्यः अपि अधिकतरोऽस्ति। 7 लाख कोटि रूप्यकाणाम् एतावान् बृहत्तमः उद्योगः, परं च भारतस्य अंशः तत्र अल्पीयान् एव। साम्प्रतं भवन्तः विचारयन्तु यत् यस्य राष्ट्रस्य पार्श्वे एतावत् रिक्तं स्यात्, परंपरा भवेत्, विविधता स्यात्, युवसन्ततिः भवेत्, किं क्रीडनकानां विपण्यां तस्य सहभागित्वम् एतावत् न्यूनं भवेत्? तत् किम् अस्मभ्यं रोचिष्यते ननु? न कदापि। एतत् श्रवणानन्तरं भवद्भ्यः अपि न रोचिष्यते। अवलोकयन्तु, सखायः क्रीडनकानाम् उद्योगः अतिव्यापकः। गृहोद्योगः भवतु, लघुतरोद्योगः वा स्यात्, MSMES इति वा स्यात्, एतैः साकं बृहदुद्योगाः वैयक्तिकाः उद्यमिनः च अस्मिन् अन्तर्भवन्ति। एनम् अग्रे सारयितुं देशेन सम्भूय श्रमः करणीयः। सम्प्रति यथा आन्ध्रप्रदेशे विशाखापट्टनमस्थः श्रीमान् CV राजुः अस्ति, तस्य ग्रामस्य एतिकोप्पका क्रीडनकानि कस्मिंश्चित् काले अति प्रचलितानि आसन्। एतेषां वैशिष्ट्यमासीत् यदेतानि काष्ठ निर्मितानि। अपरः विषयः यत् एतेषु क्रीडनकेषु भवन्तः कुत्रापि कोणं नैव लप्स्यन्ते। इमानि क्रीडनकानि प्रत्येकमपि पक्षतः वलयाकाराणि भवन्ति स्म, अतः बालानां कृते आघातशङ्का अपि निर्मूला भवति स्म। CV राजुः एतिकोप्पका क्रीडनकानां कृते अधुना निजग्रामस्य शिल्पकर्मिभिः सम्भूय सर्वथा नवीनम् अभियानम् आरभत। समुचित गुणवत्तायाः एतिकोप्पका क्रीडनकानि निर्मीय CV राजुः स्थानीय क्रीडनकानां विलुप्तं गौरवं परावर्तितवान्। क्रीडनकैः साकं वयं वस्तुद्वयं कर्तुं पारयामः। श्रियं गौरवशाली अतीतं निज जीवने पुनः क्रियया अन्वेतुं, नैजं स्वर्णिमं च भविष्यत् अपि संस्कर्तुं प्रभवामः। अहं स्वीयान् स्टार्टअप्स वयस्यान् अस्मदीयान् नवीनान् उद्यमिनः च कथयामि यत् टीम अप फॉर टॉयज आगच्छन्तु, मिलित्वा क्रीडनकानि विरचयेम। साम्प्रतं सर्वेषां कृते लोकल इति स्थानीय क्रीडनकानां कृते वोकल इति मुखरत्वस्य कालः अस्ति। आगच्छन्तु, वयं स्वीययूनां कृते किञ्चित् नवलप्रकारकाणि क्रीडनकानि, समीचीन गुणवत्तायुतानि क्रीडनकानि विरचयाम। क्रीडनकं हि तत् भवेत् यस्य उपस्थितौ शैशवं विकसेदपि विहसेदपि। वयं तादृशीनि क्रीडनकानि विरचयेम यानि पर्यावरणस्य कृतेपि अनुकूलानि स्युः। सखायः साम्प्रतं संगणकानां स्मार्ट चलभाष यन्त्राणां युगेऽस्मिन् साङ्गणकीय क्रीडानाम् अतिशयं प्रचलनमस्ति। एताः क्रीडाः यथा बालैः क्रीड्यन्ते तथैव वयस्कैरपि। परम् आसां क्रीडानां विषयवस्तूनि प्रायशः बाह्यदेशीयानि भवन्ति। यद्यपि अस्माकं देशे बहुविध विचाराः सन्दर्भाश्च सन्ति, अस्माकम् इतिहासोऽपि समृद्धः अवर्तत। किं वयं तान् विचारान् समृद्धेतिहासं चाधृत्य साङ्गणकीय क्रीडाः संयोजयितुं शक्नुमः? अहं देशस्य यविष्ठ प्रतिभाम् आह्वयामि यत् भवन्तः भारते भारताधृतानां क्रीडानाम् उपकल्पनं कुर्वन्तु। कथ्यते चापि लेट द गेम्स बिगिन। तर्हि आगच्छन्तु, क्रीडारम्भं करवाम। वयस्याः आत्मनिर्भर भारताभियाने अध्यास क्रीडाभिः क्रीडनक क्षेत्रेण च महती भूमिका निर्वोढव्यास्ति। साम्प्रतम् एतस्य अवसरोऽपि सम्प्राप्तः। शतैकवर्षपूर्वं यदा असहयोगान्दोलनम् आरब्धं तदा गान्धी महोदयेन लिखितम् आसीत् यत् असहयोगान्दोलनं देशवासिषु आत्मसम्मानम्, आन्तरिक शक्तिं च बोधयितुम् अन्यतमः प्रयासः अस्ति। अद्य वयं देशम् आत्मनिर्भरं कर्तुं प्रयताम। तर्हि अस्माभिः पूर्ण आत्मविश्वासेन अग्रे गन्तव्यमस्ति।
प्रत्येकमपि क्षेत्रम् आत्मनिर्भरं करणीयम्। असहयोगान्दोलनत्वेन यद्बीजं वप्तमासीत् तस्य आत्मनिर्भर भारतस्य वटवृक्षत्वेन परिवर्तनं साम्प्रतम् अस्माकं सर्वेषां दायित्वम्। मम प्रियाः देशवासिनः, भारतीयानां नवोन्मेषः समाधानवृत्तिश्च सर्वैः अभिनन्द्येते। यदा अनयोः साकं समर्पणभावः समवेदनाश्च योज्येते तर्हि असीमशक्तिः उद्भवति। मासारम्भेऽस्मिन् देशस्य यूनां समक्षम् एकं साङ्गणकीय उपकरण नवोन्मेषाह्वानं समुपस्थापितम् आसीत्। अस्मिन् आत्मनिर्भर भारतोपकरण नवोन्मेष आह्वाने अस्माकं युवजनैः सोत्साहं सहभागित्वं निर्व्यूढम्। प्रायः 7,000 प्रस्तावाः प्राप्ताः। तेषु अनुमानतः प्रतिशतं 66 द्वितीय तृतीय स्तरीय नगराणां युवजनैः कल्पिताः। अयं हि आत्मनिर्भर भारतस्य देशस्य च अनागतस्य कृते अतीव शुभ संकेतः विद्यते। आत्मनिर्भरोपकरण नवोन्मेष आह्वानस्य परिणामम् अवेक्ष्य भवन्तः अवश्यमेव प्रभाविताः भविष्यन्ति। पर्याप्त निरीक्षणानन्तरं भिन्नवर्गेषु प्रायः प्रतिशतं 25 मितानि उपकरणानि पुरस्कृतानि। भवन्तः अवश्यमेव एतेषां विषये जानन्तु, तेषाम् उपयोगं च कुर्वन्तु। एतेन भवन्तश्चापि किञ्चित् सङ्कल्पनायै प्रेरिताः भवितुम् अर्हन्ति। एतेषु एकः कुटुकी इति बालशिक्षणोपकरणम् अस्ति। एतेन नवप्रवर्तितोपकरणेन बालाः गीतानां कथानां च माध्यमेन गणित विज्ञान विषयेषु बहुविध ज्ञानम् अधिगन्तुं पारयन्ति। अस्मिन् अनेकानि कार्याणि क्रीडाश्च सन्ति। एवमेव एकं सूक्ष्म ब्लॉग इति सम्प्रेषणाधारात्मकम् उपकरणं वर्तते यस्य नाम कू इत्यस्ति। अस्य माध्यमेन वयं स्वीय मातृभाषायां कथ्य चलचित्र मौखिक माध्यमेन सन्देशं प्रेषयितुं शक्नुमः। एवमेव चिंगारी इत्यपि साङ्गणकीयोपकरणं युवजनेषु प्रसिद्धं वर्तते। अन्यमेकम् उपकरणम् आस्क सर्कार इत्यस्ति यस्य चैटबॉट माध्यमेन कस्याश्चिदपि सर्वकारीय योजनायाः विषये कथ्य चलचित्र मौखिकेर वा माध्यमैः विवरणम् अवाप्तुं शक्यते। एतदुपकरणं भवद्भ्यः अतीव सहायकं भवितुम् अर्हति। अन्यं स्टेप्स एट गो इति सौष्ठवोपकरणं विद्यते। भवद्भिः कियत् चलितं, कतिमिताश्च उष्माङ्काः प्रयुक्ता, एतत् सर्वम् एतदुपकरणेन गण्यते। एतच्च भवन्तं स्वास्थ्य संधारणाय उत्प्रेरितमपि करोति। एतानि कतिपयोदाहरणानि मया प्रस्तुतानि। अन्यान्यपि अनेकानि उपकरणानि पुरस्कृतानि। अनेकानि व्यापार क्रीडा संबद्धानि च संगणकीयोपकरणानि सन्ति यथा इज इक्वल टू, बुक्स एंड एक्सपेंस, जोहो, वर्कप्लेस, एफटीसी टैलेंट इत्यादयः। भवन्तः अन्तर्जाले एतेषाम् अन्वेषणं कुर्वन्तु येन अनेकविधं ज्ञानं लप्स्यते। भवन्तोऽपि अग्रे सरन्तु, किमपि नवान्वेषणं नवप्रवर्तनं वा कुर्वन्तु। भवतां साम्प्रतिकाः लघुप्रयासाः अनागते सुप्रतिष्ठित समवायत्वेन विकसिताः भविष्यन्ति। विश्वस्मिन् विश्वे च भारतस्य अभिज्ञानत्वेन स्थापिताः वर्तिष्यन्ते। भवद्भिः नैव विस्मरणीयं यत् अद्य ये समवायाः संसारे सुप्रतिष्ठिताः तेऽपि कदाचित् सद्यः उपस्थापिताः एव आसन्। मम प्रियाः देशवासिनः, अस्माकं बालाः विद्यार्थिनश्च स्वीयम् अशेष सामर्थ्यं क्षमतां च प्रदर्शयन्तु। एतस्य कृते पोषणम् अत्यावश्यकम्। अखिलदेशे सेप्टेम्बर मासः पोषणमासत्वेन आयोजयिष्यते। राष्ट्रस्य पोषणस्य च गहन सम्बन्धः भवति। अत्रैका जनोक्तिः अस्ति, यथान्नं तथा मनः इति। अर्थात् यथा अस्माकम् अन्नं भवति तथैव अस्माकं मानसिकः बौद्धिकः च विकासः भवति। बालानां पोषणस्य कृते मातॄणां पोषणमपि अपरिहार्यम्। भवन्तः किं खादन्ति, कियत् कतिवारं च खादन्ति, एतेन पोषणस्य तावान् सम्बन्धः नास्ति यावान् शरीरे आवश्यकतत्त्वानाम् आपूर्ति न भवति। अपि भवन्तः लौहं, क्षौरेयं, विक्षारं, जीवसत्वं चेत्यादीनां पोषणस्य प्रमुखतत्त्वानां ग्रहणं कुर्वन्ति। पोषणस्य अस्मिन् आन्दोलने जनसहभागित्वम् अत्यावश्यकम्। जनसहयोगेन एव एषः सफलः भविष्यति।
गतवर्षेषु अस्यां दिशायां देशे प्रभूत प्रयासाः विहिताः। विशेषतः अस्माकं ग्रामेषु जनसहयोगेन एषः जनान्दोलनत्वेन स्थाप्यते। पोषण सप्ताहानां पोषण मासानां च आयोजनेन विषयेऽस्मिन् जागर्तिः प्रसार्यते। विद्यालयेषु स्पर्धायोजनेन बोध विस्तरार्थं प्रयासाः सततं विधीयन्ते। यथा कक्षायाम् एकः नायकः भवति तथैव एकः पोषण निरीक्षकः अपि भवतु। बालानाम् अंकतालिका एव पोषणतालिका अपि भवेत् इति दिशायां प्रयासाः विधीयमानाः वर्तन्ते। पोषण मासावधौ माइगोव इति जालद्वारा एका प्रश्नोत्तरी मीम स्पर्धा चापि भविष्यतः। भवन्तः अत्र सहभागित्वं गृह्णन्तु, अन्याश्चापि उत्प्रेरयन्तु। सखायः, यदि भवद्भिः गुजराते सरदार वल्लभ भाई पटेलस्य स्टैच्यू ऑफ यूनिटी इत्यत्र विहारावसरः लब्धः, साम्प्रतं च यदा कोविड संकटानन्तरं वा तत्र गमिष्यन्ति भवन्तः तदा द्रक्ष्यन्ति यद् अत्रैकम् अपूर्वं पोषणोद्यानं स्थापितम्। तत्र क्रीडा माध्यमेन सानन्दं च पोषण विषयकं ज्ञानम् अधिगन्तुं शक्ष्यते। सखायः, भारतं विशालं राष्ट्रम्। पानाशनयोः अत्र बहुवैविध्यम्। देशे 6 ऋतवः, भिन्न क्षेत्रेषु ऋतोः अनुकूलानि खाद्यान्नानि उद्भवन्ति। एतेन क्षेत्रीयस्य ऋतुकालस्य अनुसारेण स्थानीय भोज्यानां अन्नफलशाकादीनां समावेशेन पोषण योजना निर्धारणीया। करम्भक, लंगूर, महागोधूमादीनि रुक्षान्नानि अतिपोषकाणि भवन्ति। एकः भारतीय कृषिकोशः निर्मीयते यस्मिन् देशस्य प्रत्येकं जनपदे किम् उत्पाद्यते, तस्य पोषणस्तरः कियत् इति विषयकं पूर्णं वृत्तं संग्रहीष्यते। इदं भवतां कृते बहुपयोगी भवितुम् अर्हति। आगच्छन्तु, पोषण मासे पौष्टिक भोजन ग्रहणाय अन्येभ्यश्च स्वास्थ्य संधारणस्य प्रेरणायै सन्नद्धाः भवेयुः। मम प्रियाः देशवासिनः, गतदिनेषु यदा वयं स्वीय स्वातंत्र्य दिवसम् आयोजयन्तः स्मः तर्हि एकं रुचिरवृत्तं मम ध्यानाकर्षणम् अकरोत्। वृत्तमिदम् अस्माकं सुरक्षाबलानां सुभटद्वयस्य विषये अस्ति। एतयोः अन्यतरः सोफी, अन्यश्च विदा इत्यस्ति। एतौ भारतीय सेनानां श्वानौ स्तः, यौ हि सेनाध्यक्षाणां कमेण्डेशन कार्ड इत्यनेन सभाजितौ। सोफी, विदा चैतत् सम्मानम् अधिगतवन्तौ यतो हि ताभ्यां देशरक्षायै स्वीयं कर्तव्यम् अनात्मभावेन निर्व्यूढम्। अस्माकं सेनासु सुरक्षाबलेषु च बहवो निर्भीकाः श्वानाः सन्ति, ये देशाय जीवन्ति, देशरक्षायै च प्राणार्पणं कुर्वन्ति। नैकेषु विस्फोटेषु, आततायिनां षड्यन्त्रोपशमनाभियानेषु अनेकैः श्वानबलैः विशेष भूमिका निर्व्यूढा। किञ्चित् काल पूर्वं मया देशरक्षायां श्वानबलानां भूमिका विषये विस्तरेण ज्ञातम्। अनेकाः कथाश्चापि श्रुताः। एकेन बलरामाख्येन श्वानेन षडुत्तर-2000 वर्षे अमरनाथ यात्रा मार्गे बहुमात्रिकं प्रच्छन्न विस्फोटकम् अन्विष्टम्। 2000 वर्षे भावना इत्यनया आईईडी विस्फोटकम् अन्विष्टम्। अस्य निस्तारण प्रसंगे आतंकवादिभिः आईईडी इति विस्फोटितं, येन एषा हुतात्मत्वम् अवाप्नोत्। कतिपय वर्ष पूर्वं छत्तीसगढ़स्य बीजापुरे केन्द्रीयारक्षितारक्षिबलानां घ्राणज्ञश्वानः हुतात्मा सञ्जातः। विगत दिनेषु भवद्भिः स्वीय दृश्यवाहिनीषु अतीव भावुकं दृश्यं दृष्टं भवेत् यत् बीड इति क्षेत्रस्य आरक्षिणः स्वीयं श्वान सहभागिनं रॉकी इत्येनं ससम्मानम् अन्तिमं सौप्रस्थानिकं व्याहृतवन्तः। रॉकी श्वानेन 300 अपराधानां समाधाने आरक्षिणां साहाय्यं विहितम्। आपदा प्रबन्धने निस्तारणाभियानेषु च श्वानानां महती भूमिका भवति। भारते राष्ट्रीय आपदा प्रतिकरण बलेन एनडीआरएफ इत्यनेन श्वानाः प्रशिक्षिताः सन्ति। एतानि श्वानबलानि भूकम्पे, भवनध्वंसे, अवशेषसक्तानां जनानाम् अन्वेषणे च विशेषज्ञाः भवन्ति। सखायः,
अहम सूचितोऽस्मि यत् भारतीय प्रजातीनां श्वानाः अपि उत्तमाः दक्षाश्च भवन्ति। भारतीय अभिजातिषु मुधोल हाउंडः, हिमाचलीय हाउंडः, राजापलायमः, कन्नी, चिप्पीपराई, कोम्बाई इत्यादयः श्रेष्ठ प्रजातयः सन्ति। एतेषां परिपालनव्ययः सीमितः। एते च भारतीय परिवेशे समायोजिताश्चापि भवन्ति। साम्प्रतम् अस्माकं सुरक्षाबलानि एतान् भारतीय प्रजातीयान् शुनः स्वीय सुरक्षातन्त्रे योजयन्ति। विगत समये सेनाभिः, केन्द्रीयोद्योगिक सुरक्षा बलेन, राष्ट्रीय सुरक्षा बलैश्चापि प्रशिक्षितानि मुधोल हाउंड इति प्रजातीय श्वान बलानि समावेशितानि। केन्द्रीयारक्षितारक्षिबलैः कोम्बाई प्रजातीयाः श्वानाः नियोजिताः। भारतीय कृष्यनुसन्धान परिषद अपि भारतीय प्रजातीयेषु श्वानेषु अनुसन्धानं करोति। अस्योद्देश्यः भारतीय श्वान प्रजातीनाम् उन्नतीकरणम्, उपयोग संवर्धनं चास्ति। भवन्तः अन्तर्जाले एतेषां नामानि अन्वेषयन्तु, एतेषां विषये जानन्तु। अवश्यमेव भवन्तः एतेषां सौष्ठवं गुणसम्पदां च अवेक्ष्य आश्चर्यान्विताः भविष्यन्ति। अनागते यदापि भवन्तः श्वानपालनाय विचारयन्तु तदा एतेषु कमपि भारतीय प्रजातीयं श्वानं गृहे नयन्तु। आत्मनिर्भर भारतं यदा जनमनः मन्त्रं भवति तदा एषः विषयोऽपि नैव विगणनीयः। मम प्रियाः देशवासिनः, कतिपय दिवसानन्तरं सेप्टेम्बर मासस्य 5 अहनि वयं शिक्षक दिवसं मानयिष्यामः। यदा वयं स्वीय सफलां जीवनयात्रां चिन्तयामः तदा कस्यचित् शिक्षकस्य स्मरणम् अवश्यमेव भवति। तीव्रतया परिवर्तमाने काले, कोरोना संकट काले च अस्माकं शिक्षकाणां पुरतः अपि समयेन साकं परिवर्तनस्य आह्वानं समुपस्थितम्। अहं नन्दितोऽस्मि यदस्माकं शिक्षकैः न केवलम् एतदाह्वानं स्वीकृतम् अपितु अवसरत्वेनापि समाशोधितम्। शिक्षणे प्रविधेः उपयोगः कथम् अभिवर्धनीयः, नूतन शिक्षण प्रविधीनां प्रयोगः कथं कर्तव्यः, विद्यार्थिभिः सहयोगः कथं वर्धनीयः इत्यादिषु अस्माकं शिक्षकैः सहजानि समाधानानि अधिगतानि, स्वीय छात्रेभ्यश्च अन्तरितानि। अद्य देशे सर्वत्र नवोन्मेषाः सम्पाद्यमानाः। शिक्षकाः छात्राश्च सम्भूय नवाचरणं कुर्वन्ति। अहम् आशान्वितः अस्मि यद् राष्ट्रिय शिक्षा नीति माध्यमेन आमूलं परिवर्तनम् आगम्यमानम्। अस्माकं च शिक्षकाः एतस्य लाभं छात्रेभ्यः प्रसारयितुं केन्द्रीय भूमिकां निर्वक्ष्यन्ति। सखायः, विशेषतश्चास्माकं शिक्षकबन्धवः, 22-द्विसहस्रतमे वर्षे अस्माकं देशः स्वतन्त्रतायाः 75तमं वर्षपूर्तिपर्व आयोजयिष्यति। स्वतन्त्रतापूर्वम् अस्माकं देशे स्वातन्त्र्य संघर्षस्य सुदीर्घ परम्परा अवर्तत। देशस्य कोऽपि भागः नासीत् यत्र स्वातन्त्र्य सैनिकैः प्राणार्पणं नैव कृतं, सर्वस्वं वा नैव उत्सृष्टम्। अस्माकं साम्प्रतिकैः नागरिकैः विद्यार्थिभिश्च स्वातन्त्र्य संघर्षस्य अस्य च नायकानां विषये अवश्यमेव ज्ञातव्यम्। स्वीये जनपदे क्षेत्रे वा स्वातन्त्र्यान्दोलने किं जातं, कथम् अभवत्, कः हुतात्मत्वम् आप्तवान्, कः कियत्कालं यावत् कारानिबद्धः, एतादृग्वृत्तं यदा अस्माकं विद्यार्थिनः ज्ञास्यन्ति तदा तेषां व्यक्तित्वे तस्य प्रभावः अपि प्रतिबिम्बितः भविष्यति। अस्य कृते महत् प्रयासः आचरणीयः, यस्मिन् अस्माकं शिक्षकाणां विशिष्टं दायित्वं वर्तते। भवन्तः यस्मिन् जनपदे सन्ति तत्र विगत शताब्देषु स्वातन्त्र्य संघर्षे कापि विशिष्ट घटना घटिता न वा, एतद्विषये अनुसन्धानं कारयितुं शक्यते। एतस्य लेखनं विद्यालयस्य पक्षतः कर्तुं पार्यते। भवतां नगरे स्वातन्त्र्य समर संबद्धं यदि किमपि स्थलं विद्यते तदा छात्राः तत्र नेतव्याः। कस्यचित् विद्यालयस्य विद्यार्थिनः स्वतन्त्रतायाः 75तमे वर्षे 75 नायकानां विषये काव्यानां, नाटकानां वा लेखनं कर्तुं शक्नुवन्ति।
भवतां प्रयासाः देशस्य सहस्रं लक्षान् वा नायकान् प्रत्यक्षीकरिष्यन्ति ये देशाय जीवनं सन्धारितवन्तः प्राणांश्चार्पितवन्तः। तेषां नामानि समयेन साकमेव विस्मृतानि। यदि वयम् एतादृशान् महानुभावान् सम्मुखं करिष्यामः अपि च स्वतन्त्रतायाः 75तमे वर्षे तान् स्मरामः तर्हि तेभ्यः पारमार्थिकः श्रद्धाञ्जलिः भविष्यति। वयं सेप्टेम्बर् मासस्य 5मे दिने शिक्षक दिवसम् आयोजयामः इति कृत्वा शिक्षकमित्राणि समाह्वयामि यत् ते अस्य कृते परिवेश निर्माणं कुर्वन्तु, सर्वांश्च योजयन्तु, सर्वे च मिलित्वा प्रयासं कुर्वन्तु। मम प्रियाः देशवासिनः, देशः अद्य यां विकास यात्रां प्रति याति अस्याः सफलता तदैव सुखदा भविता यदा प्रत्येकमपि देशवासी अस्यां समाविष्टः स्यात्। अस्याः यात्रायाः यात्री भवेत्, अस्य पथः पथिकः स्यात्। अतः एतद् आवश्यकं यत् प्रत्येकमपि देशवासी स्वस्थः भवेत्, सुखी स्यात्। वयं च सम्भूय कोरोना संक्रमणं पूर्णतया विजयेम। कोरोना तदैव पराजयिष्यति यदा भवन्तः सुरक्षिताः स्थास्यन्ति, यदा भवन्तः 2 गज की दूरी, मास्क जरूरी इति संकल्पं संपूर्णरीत्या पालयिष्यन्ति। भवन्तः सर्वे स्वस्थाः तिष्ठन्तु, सुखिनः सन्तु। एताभिः शुभकामनाभिः साकम् आगामिनि मनोगतं प्रसारणे पुनः मेलिष्यामः। भूरिशो धन्यवादाः। नमस्कारः।